श्रीमन्नारायणीयम् दशकम् उपश्लोकोत्पत्तियं जरासन्धयुद्धौ सैरन्ध्र्यास्तदनुचिरं स्मरातुराया सललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्या प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथं प्रमदसं भ्रमकं प्रपयोधरां मुदा रहसिताम् रमयाञ्जकृषे सुखम् पृष्टावरं पुनरसाववृणोद्वरा कि भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेल् बुध एव कामम् सामीप्यमस्त्वनिशमित्यपि नाब्रवीत् किम् ततो भवान् देव निशासु कासुचिम् मृगीदृशम् ताम् निभृतम् विनोदयन् अदादुपश्लोक इति श्रुतम् सुतम् स नारदा अक्रूरमन्दिरमितोऽथबलोद्धवाभ्यामभ्यर्चितो बहुनुतो मुदितेन तेन येन विसृज्य विपिनागतपाण्डवेयवृत्तं विवेदिथ तथा धृतराष्ट्रचेष्टाम् विघाता जामातुः परमसुकृत्वा भोजनृपते जरासन्धे रुन्धत्यनवधिरुषान्धरथ मथुराम् रथाद्यैरलब्धैः कतिपयबलस्त्वं बलयुतस्त्रयो विंशत्यक्षोगिणितपनीतं समहर्थाः बद्धं बलादथ बलेन बलोत्तरं त्वम् भूयो बलोद्यमरसेनमुमोचितैनं निःशेषदिग्जयसमाकृतविश्वसैन्याल् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीं भग्नस्य लग्नहृदयोपि नृपैः प्रणुन् युद्धं त्वया व्यधितषोडशकृत्व एवम् अक्षौहिणी शिव शिवास्य जघन्थ विष्णो सम्भूय सैकनवतित्रिशतं तदानीम् अष्टादशेऽस्य समरे समुपेयुषित्वं दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या त्वष्ट्राविधाप्य पुरमाशु पयोधिमध्ये तत्राथयोगबलतः स्वजनाननैषीः पद्भ्यां त्वम्बद्ममालीचकितैव पुरा निर्गतो धावमानो म्लेच्छेशेनानुयातो वध सुकृतविहीनेन शैलेन्यलैषीः सुप्तेन द्रुतमथ द्रुतमथमुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्तः सुललितवपुषा तस्थिषे भक्तिभाजे। ऐक्ष्वागोगम् विरक्तोऽस्म्यखिल नृपसुखाय तुप्रसादैककाङ्क्षी हा देवेदि स्तुवन्दम् बरविततिषुतम् निःस्पृहम् हृष्यन् मुक्ते च भक्तिम् धृतसकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्यै तपैति च तदा प्रार्थलोकप्रतीत्यै तदनुमधुरां गत्वा हत्वा च मुं यवनाहृताम् मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायित्वा जलधि नगरी या तो वातालयेश्वर पाहि